नमस्ते मित्राणि संभाषण संस्कृतं वार्तावाहिनी संस्कृत कार्यक्रमाय स्वागतं सुस्वागतं। मित्राणि अद्य वयं संस्कृतेन एकां कथां शृण्मः। कथायाः नाम अस्ति कपोतस्य अतिथिसत्कारः। कश्चन व्याधः आसीत्। सः अतीव दुष्टः निष्करुणः च। एकदा सः वनं गतवान्। तत्र जालं प्रसारितवान्। एका कपोता जाले पतिता। तां कपोतां पञ्जरे स्थापयित्वा व्याधः अग्रे अग्रे गतवान्। तदा अकस्मात् महती वृष्टिः आरब्धा। महता वेगेन वायुः वाति स्म अपि। भीतः व्याधः आश्रयम् अन्विष्यन् कस्यचित् महावृक्षस्य अधः आगतवान्। सः उक्तवान्, भोः, अत्र यः वासं करोति तम् अहं शरणं गतः अस्मि। सः मां रक्षतु इति। तस्मिन् वृक्षे कश्चन कपोतः वासं करोति स्म। सः एव व्याधेन गृहीतायाः कपोतायाः पतिः आसीत्। कपोतः व्याधस्य पञ्जरे स्थितां पत्नीं दृष्टवान्। तदा सा कपोता पतिम् उक्तवती, भोः कान्ता, इदानीम् एषः व्याधः शीतार्तः क्षुधार्तः च सन् अस्माकं गृहम् आगतवान् अस्ति। एतस्य व्याधस्य सत्कारः भवता करणीयः। व्याधः मां बद्धवान् इति भवान् मा चिन्तयतु। एतस्य सत्कारं करोतु इति। पत्न्याः वचनं कपोतः अङ्गीकृतवान्। सः अंगारकम् आनीय शुष्कैः पर्णैः अग्निं ज्वालितवान्। व्याधम् उक्तवान्, भोः व्याध, एतेन अग्निना भवान् स्वस्य शीतबाधां दूरीकरोतु इति। अनन्तरं कपोतः चिन्तितवान्, एषः व्याधः मम अतिथिः अस्ति। एषः इदानीं बुभुक्षितः अस्ति। एतस्मै दातुं कोऽपि आहारः अत्र नास्ति। किं करोमि इति। एवं चिन्तयित्वा सः व्याधम् उक्तवान्, भोः अतिथिमहाशय, भवान् एकं क्षणं तिष्ठतु। इदानीं भवते आहारं सिद्धं कृत्वा ददामि इति। अनन्तरं कपोतः स्वयम् अग्निं प्रविष्टवान्। मम मांसं व्याधः खादतु इति तस्य आशयः आसीत्। कपोतस्य त्यागं दृष्टवतः व्याधस्य लज्जा जाता। सः करुणया कपोतां पञ्जरतः बन्धविमुक्तां कृतवान्। तदा पति विरह पीडिता कपोता अपि अग्निं प्रविष्टवती। एतत् दृष्टवतः व्याधस्य मनसः परिवर्तनं जातम्। एतादृशाः पक्षिणः अपि धर्माचरणं कुर्वन्ति। अहं तु अन्येषां प्राणिनां प्राणानाम् अपहरणं कुर्वन् अधर्मेण जीवामि। एतत् अनुचितम् इति
चिन्तयित्वा सः व्याधः अपि अग्निं प्रविश्य प्राणार्पणं कृतवान्। अनन्तरं ते त्रयः अपि स्वर्गं गतवन्तः। धन्यवादः। नमस्ते।